श्री अङ्गारकाष्टोत्तरशतनामावलिः ॐ महीसुता ओम ॐ महाभागजनमः ॐ मङ्गलजनमः ॐ मङ्गलप्रदा जनमः ॐ महावीराजनमः ॐ महाशूराजनमः ॐ महाबलपराक्रमजनमः महारौद्रजनम ओम महाभद्र जनम माननीय जनम दयाक ओम अपर्वण जनम क्रूरा जनम पाप पाप विवर्जिताजन ओं सुप्रदीप जनम ॐ नमः ॐ सुब्रह्मण्याजनमः वं सुखप्रदा जनमः ॐ नमः ॐ वरेण्याय नमः वं वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्रा जनमः ॐ नमः ं विदुरस्था जनमः वं विभावसे नमः वं नक्षत्रचक्रसञ्चारिणे नमः वं क्षत्रपा जनमः वं क्षात्रवर्जिता जनमः वं क्षयवृद्धिविनिर्मुक्ता जनमः वं क्षमायुक्ता जनमः ॐ विचक्षणा जनम ॐ अक्षीणफलदा जनमः ॐ चतुर्गोचरा जनमः ॐ वीतरागा जनम ॐ वीतभया जनमः वो विज्वरा जनमों विश्वकारणाजनमं नक्षत्रराजसञ्चारा जनम ॐ नानाभजनकृन्तना नमः ॐ कमनीया नमः ॐ दयासाराय नमः वोम कनक कनक भूषणा जनमः वोम भय ज्ञानाय नमः वोम भव्य फलदाय नमः वोम भक्ता भयवर वर प्रदाय नमः वोम शत्रु हन्त्रे नमः वोम समोपेताय नमः वोम शरणागत पोषकाय नमः वोम साघसाय नमः वोम सद्गुणा वाम साधभे नमः वाम समर दुर्जजाय नमः वाम दुष्ट दोराय नमः वाम शिष्ट पूज्याय नमः वाम सर्व कष्ट निवारकाय नमः वाम दुश्चेष्ट वारकाय नमः वाम दुःख भंजनाय नमः वाम दुर्धराय नमः वाम हरजय नमः दुखस्वप्नहे नम वुर्धर्ष जनम वो दुष्टगर्भ विमोचका जनम वो भरद्वाजगुणोदूता जनम ओम भूषुता जनम वो भव्यभूषण जनम वो रक्तांबरा जनम वो रक्त वपुषे नम वो भक्तपातरा जनम वम चतुर भुजा जनमहं गदाधारिणे नमः धारिणे नमहं वम मैशवाहना जनमहं वम अमिताशना जनमहं वम मिताशना जनमहं वम शक्तिशूल धरा जनमहं वम शक्ता जनमहं वम शास्त्र विद्या विसर्गदा जनमहं तार्किका जनमहं ॐ तापसाधाराय नमः ॐ तपस्विने नमः ॐ ताम्रलोचनाजनमः ॐ नमः ॐ रक्तकिञ्जल्कसन्निभाजनमः ॐ गोत्राधिदेवताजनमः ॐ गोमध्यचरा जनमः ॐ नमः ॐ असृजे नमः ॐ अङ्गारका जनमक्त्रे नमः ॐ देवाधीशजनमः वं जनार्दनजनमः ॐ सूर्ययाम्यप्रदेशस्थजनमः ॐ यौवनजनमः ॐ याम्यदिङ्मुखजनमः ॐ त्रिकोणमण्डलगता जनमः ॐ त्रिदशाधिपसन्नुता जनमः वाम सूचा येन नमः हाँ। वाम सूचिकरा जननमः हाँ। वाम सूरा जननमः वाम सूचिवश्य जननमः हाँ। वाम सुभावा जननमः हाँ। वाम मैश विरचिकरा शीशा वाम मेधाविने नमः वाम मितभाजिने नमः वाम सुखप्रदा जननमः वाम सूरूपाक्षा जननमः ं सर्वाभीट्टफलप्रदा नमः ं श्रीमते नमः इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम् अङ्गारक महीसुतो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो नः क्रूरः तापपापविवर्जितः सुप्रतीपः सुतां राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्बादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः वी विदूरस्थो वी विभावसुः नक्षत्रचक्रसंचारी क्षत्रपोक्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणपलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वकारणः नक्षत्रराशिसंचारः नानाभय निकृन्तनः दयासारः कनक्कनकभूषणः भयग्नो भव्यफलदः भक्ताभय वरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालन तत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधर शक्तः शस्त्रविद्या विशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्त किंचल गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको भक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्य दिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुभावहः मेषवृश्चिकराशिषो मेधाविमितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम्

वोम महा रौद्राय नमः वोम महा भद्राय नमः वोम माननीयाय नमः वाम दयाकराय नमः वोम मानदाय नमः वोम अपर्वनाय नमः वोम क्रूराय ताप पाप विवर्जिताय नमः वोम सुप्रदीपाय नमः ॐ नमः वं सुब्रह्मण्या नमः वं सुखप्रदा जनमः ॐ वक्रस्तम्भादिगमनाजनमः ॐ नमः जनमं वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्रा जनमः ॐ नमः ॐ विदुरस्था जनमः वं विभावसे नमः वो नक्षत्रचक्रसञ्चारिणे नमः वं क्षत्रपा जनमः वं क्षात्रवर्जिता जनमः वं क्षयवृद्धिविनिर्मुक्ता जनमः ॐ क्षमायुक्ता जनमः ॐ विचक्षणा जनम ॐ अक्षीणफलदा नमः ॐ चतुर्गोचरा जनमः ॐ वीतरागजनमं वीतभया जनम ॐ विज्वराजनमः वो नमः ॐ नक्षत्रराजसञ्चारा नमः ॐ नानाभजन्कृन्तना नमः ॐ कमनीया नमः ॐ दयासाराय नमः वो कनकभूषण वो भव्य वो भव्यफलदा जनम भक्ता भयवरप्रदनम वो शत्रुंत्रे नम वो समोपेता जनम वो शरणपोषक जनम ओसा जनम ओणाध्यक्ष जनम वाम साधभे नमः वाम समर दुर्जजाय नमः वाम दुष्ट दोराय नमः वाम शिष्ट पूज्याय नमः वाम सर्व कष्ट निवारकाय नमः वाम दुश्चेष्ट वारकाय नमः वाम दुःख भंजनाय नमः वाम दुर्धराय नमः वाम हरजय नमः दुखस्वपन नम वुर्धर्षा जनम वो दुष्टगर्भ विमोचका जनम ओरद्वाजगुणोद्भूता जनम ओम भूषुता जनम वो भव्यभूषण जनम वो रक्तांबरा जनम रक्तवपुषे रक्त वपुषे भक्तपालन तत्परा जनम चतुर्भुजन गदाधारिणे नम वो मेषवाहना जनम ओम अमितसना जनम ओम मितासना जनम ओ शक्तिशूलधरा जनम शक्ता जनम ओस्त्रशारदा जनम वो तारकिजन ॐ तापसाधाराय नमः ॐ तपस्विने नमः ॐ नमः ॐ तप्तकाञ्जनसंकाशाजनमः ॐ रक्तकिञ्जल्कसन्निभाजनमः ॐ नमः ॐ गोमध्यचराज नमः ॐ गुणविभूषणजनमः असृजय नमः ॐ अङ्गारकजनमः वो भक्त्रे नमः ॐ देवाधीशजनमः वं जनार्दनजनमः वं सूर्ययाम्यप्रदेशस्थजनमः ॐ यौवनजनमः वं जनमः ॐ त्रिकोणमण्डलगता जनमः ॐ त्रिदशाधिपसन्नुता जनमः वाम सूचा येन नमः वाम सूचिकरा जननमः वाम सूरा जननमः वाम सूचिवश्य जननमः वाम शुभाभाव जननमः वाम मैश विरचिकरा शीशा वाम मेधाविने नमः वाम मितभाजिने नमः वाम सुखप्रदा जननमः वाम सूरुप अक्षरा ं सर्वाभीट्टफलप्रदा नमः ॐ श्रीमते नमः इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम् महीसुतो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो पर्व क्रूरः तापपापविवर्जितः सुप्रतीपस्सुतां राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्बादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपोक्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणपलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वणः नक्षत्रराशिसंचारः नानाभय कमनीयो दयासारः कनत्कनकभूषणः भयग्नो भव्यफलदः भक्ता भयवरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुसमर दुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालनतत्परः तत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधर शक्तः शस्त्रविद्या तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्त गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको भक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्य दिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुभावहः मेषवृश्चिकराशीषो मेधाविमितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम् श्री अङ्गारकाष्टोत्तरशतनामावलिः ॐ महीसुताय नमः ॐ महाभागाय नमः ॐ नमः ॐ मङ्गलप्रदा नमः ॐ नमः ॐ महाशूराय महा नमः ॐ महाबलपराक्रमाय नमः महारौद्रजनम ओम महाभद्र जनम माननीय जनम दयाक ओम मानदन ओम अपर्वण ओं क्रूरा जनम ताप पाप विवर्जिताजन ओं सुप्रदीप जनम ॐ नमः वं सुब्रह्मण्या नमः वं सुखप्रदा जनमः ॐ वक्रस्तम्भादिगमनाजनमः ॐ नमः जनमं वरदाय नमः ॐ सुखिने नमः ॐ वीरभद्रा जनमः ॐ नमः ॐ विदुरस्था जनमः वं विभावसे नमः वं नक्षत्रचक्रसञ्चारिणे नमः वं क्षत्रपा जनमः वं क्षात्रवर्जिता जनमः वं क्षयवृद्धिविनिर्मुक्ता जनमः वं क्षमायुक्ता जनमः ं विचक्षणा जनमः ॐ अक्षीणफलदा जनमः ॐ चतुर्गोचरा जनमः ॐ नमः वो वीतभयाय नमः वो विज्वरा नमः ॐ विश्वकारणाजनमः ॐ नक्षत्रराजसञ्चारा जनम ॐ नानाभजन् कृन्तना जनम ॐ कमनीया नमः ॐ दयासाराय नमः वोम कनक कनक भूषणा जनमः वोम भय ज्ञानाय नमः वोम भव्य फलदाय नमः वोम भक्त भय वर प्रदाय नमः वोम शत्रु हन्त्रे नमः वोम समोपेताय नमः वोम शरणागत पोषकाय नमः वोम साघसाय नमः वोम वाम साध भेद जनवा हैं, वाम सामर दुर्जय जनवा वाम दुष्ट दूरा जनवा हैं, वाम सिस्ट पूज्य जनवा वाम सर्व कष्ट निवारकाय जनवा हैं, वाम दुष्टेष्ट वारक जनवा वाम दुख भंजनाय जनवा हैं, वाम दुर्धरा जनवा हैं, वाम घर ये दुखस्वप्नहे नम वुर्धर्ष जनम वो दुष्टगर्भ विमोचका जनम वो भरद्वाजगुणोद्भूता जनम भूषुता जनम भव्य भव्यभूषण जनम वो रक्तांबरा जनम वो रक्तवपुषे नमः नम भक्तपालन भक्तपातरा जनम वम चतुर्भुजा जनमः वम गदाधारिणे नमः वम मेशवाहनाय नमः वम अमिताभसनाय नमः वम अमिताभसनाय नमः वम शक्तिशूलधराय नमः वम शक्ता जनमः वम शास्त्र विद्याविशारदाय नमः वम तार्किका ॐ तापसाधाराय नमः ॐ तपस्विने नमः ॐ ताम्रलोचनाजनमः ॐ नमः ॐ रक्तकिञ्जल्कसन्निभाजनमः ॐ गोत्राधिदेवताजनमः ॐ गोमध्यचरा जनम ॐ नमः ॐ असृजे नमः ॐ अङ्गारकजनमः वो वक्त्रे नमः ॐ देवाधीशजनमः वं जनार्दनजनमः ॐ सूर्ययाम्यप्रदेशस्थजनमः ॐ यौवनजनमः ॐ याम्यदिङ्मुखजनमः ॐ त्रिकोणमण्डलगता जनमः ॐ त्रिदशाधिपसन्नुता जनमः वाम सूचा येन नमः वाम सूचिकरा जननमः वाम सूरा जननमः वाम सूचिवश्य जननमः वाम शुभावह जननमः वाम मैश विरचिकरा शीषा वाम मेधाविने नमः वाम मितभाषिने नमः वाम सुखप्रदा जननमः वाम सूरुप अक्ष ं सर्वाभीट्टफलप्रदा नमः ॐ श्रीमते नमः इति अङ्गारक अष्टोत्तरशतनामावलिः सम्पूर्णम् अङ्गारक अष्टोत्तरशतनामस्तोत्रम् तो महाभागः मङ्गलो मङ्गलप्रदः महावीरो महाशूरः महाबलपराक्रमः महारौद्रो महाभद्रमाननीयो दयाकरः मानदो पर्व क्रूरः तापपापविवर्जितः सुप्रतीपः सुतां राक्षः सुब्रह्मण्यो सुखप्रदः वक्रस्तम्बादिगमनः वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षः वी विदूरस्थो वी विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपोक्षात्रवर्जितः क्षयवृद्धिविनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणपलदश्चैव चतुर्गोचर एव च वीतरागो वीतभयः विज्वरो विश्वणः नक्षत्रराशिसंचारः नानाभय निकृन्तनः दयासारः कनत्कनकभूषणः भयग्नो भव्यफलदः भक्ताभय वरप्रदः शत्रुहन्ता शमोपेतः शरणागतपोषकः साहसो सद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षः दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतः भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुः भक्तपालन तत्परः चतुर्भुजो गदाधारी मेषवाहो मिताशनः शक्तिशूलधरः शक्तः शस्त्रविद्या विशारदः तार्किकस्तामसाधारस्तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशः रक्तकिञ्चल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः असृगङ्गारको भक्ता देवाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थः यौवनो याम्य दिङ्मुखः त्रिकोणमण्डलगतो त्रिदशाधिपतिः सुतः शुचिः शुचिकरशूरः मेषवृश्चिकराशीशो मेधाविमितभाषिणः सुखप्रदः सुरूपाक्षः सर्वाभीष्टफलप्रदः अङ्गारकग्रहस्यैवं नाम्नामष्टोत्तरं शतम्